त्वा गणपतिं हवामहे कविं कवीनामुपमश्रवस्तमम्। ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनः शृण्वन्नोतिभिः सीदसादनम्। निषुसीद गणपते गणेषु त्वामाहुर्विप्रतमं कवीनाम्। न ऋते त्वत्क्रियते किञ्चनारे महामर्कं मघवन् चित्रमर्च। अभिख्यानो मघवन्नाधमानान् सखे बोधिवसुपते सखीनाम्। रणं कृधि रणकृत्सत्यशुष्मा भक्ते चिदा भजा राजे अस्मान्। ॐ शान्तिः शान्तिः शान्तिः।